संविदाः आग्रज सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्रीवरसिद्धिविनायकस्वामिने नमः इति धूपमान् ग्रापयामि घण्टानादं ग्रापयामि साक्षन्द्रवक्रसंयुक्तं मणिना योजितं प्रियो गृहाणमण्डलं दीपो त्रैलोक्यदीपदापः भक्तादीपं प्रयस्यामि देवाय परमात्मने नमोऽस्तु ते श्रीवरसिद्धिविनायकस्वामी देवताय नमः धूपं ग्रापयामि घण्टानादं ग्रापयामि साक्षात् दीपं सन्दर्शयामि फलेन निवेदयामि नक्षत्रों को पुष्पं दीपं దగ్గర పెట్టండి श्रीवरसिद्धिविनायकस्वामिने नमः इति पुष्पाञ्जलिं समर्पयामि साक्षात् इति दीपं सन्दर्शयामि नमस्करोमि वरसिद्धिविनायकस्वामिने नमो नमः फलेन स्नापयामि